पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे भुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नः पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषतो गावो दुग्धा गोपालनन्दन पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदि कैवर्तगः केशव पाराशर्यवचः सरोचममलं गीतार्थगन्धोत्कटं नानाज्ञानककेसरं हरिकथा संबोधना बोधितं। लोके सज्जनषट्पदैरहरः वेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसः पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणः। देवाय तस्मै नमः देवाय तस्मै नमः देवाय तस्मै नमः। ओम नमो भगवते वासुदेवाय श्रीकृष्णाय परब्रह्मणे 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 नमः। वयं त्रयोदश श्लोकपर्यन्तं पठितवन्तः। इदानीं चतुर्दशः
श्लोकः 11 अध्यायः तत्र 14 श्लोकः प्रथमं श्लोकं पठामः तदनन्तरं वयम् अर्थविषये चिन्तनं कुर्मः ततः स विस्मयाविष्टो हर्षरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत तस्य पदच्छेदः ततः सः विस्मयाविष्टः विस्मयाविष्टो इति अस्ति खलु विस्मयाविष्टः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिः अभाषत कृताञ्जलिरभाषत कृताञ्जलिः अभाषत ततः सः विस्मयाविष्टः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिः अभाषत पदानाम् अर्थः ततः तदनन्तरम् इत्यर्थः इदानीं पूर्वश्लोकतः तस्य अनुवर्तनं भवति तदनन्तरं यदा विश्वरूप दर्शनं चलति तदा भगवान् यदा स्वस्य समग्रं रूपं दर्शितवान् तदानीम् अर्जुनः विस्मयाविष्टः सन् सः वदति तदनन्तरं ततः अनन्तरं सः विस्मयाविष्टः इत्युक्ते आश्चर्योपेतः आश्चर्यचकितः सः सम्पूर्णम् अद्भुत स्तब्धः जातः सः अनन्तरं तस्मिन् किं किम् अभवत् दर्शने हृष्टरोमा इत्युक्ते रोमाञ्चकञ्चुकितः जातः सः सरोमाञ्चः रोमाञ्चसहितः सः धनञ्जयः अर्जुनः प्रणम्य भगवन्तं प्रणम्य नमस्कृत्य शिरसा स्वस्य शिरसा स्वस्य शीर्षेण स्वस्य मस्तकेन भगवन्तं नमस्कृत्य देवं कृष्णं कृताञ्जलिः बद्धाञ्जलिः अभाषत एवम् अवदत् इत्यर्थः प्रत्येकं पदानाम् अर्थबोधः जातः इति चिन्तयामि सामान्यतया सामान्यपदानि एव सन्ति अनन्तरं सः ततः सः विस्मयाविष्टः आश्चर्योपेतः हृष्टरोमा सरोमाञ्चः धनञ्जयः अर्जुनः भगवन्तं प्रणम्य देवं कृष्णं प्रणम्य शिरसा शीर्षेण भगवन्तं प्रणम्य कृताञ्जलिः बद्धाञ्जलिः अभाषत एवम् उक्तवान् अन्वयः कथं भवति ततः हृष्टरोमा सः धनञ्जयः विस्मयाविष्टः शिरसा देवं प्रणम्य कृताञ्जलिः अभाषत सामान्य अर्थः श्लोकस्य अनन्तरं सरोमर्षः
सः अर्जुनः विस्मितः शिरसा देवं प्रणम्य कृताञ्जलिः अभाषत। सामान्यरीत्या एव तस्य अर्थः अस्ति, सरलतया वयम् अवगन्तुमपि शक्नुमः। अत्र कानिचन पदानि विशेषेण अस्माभिः द्रष्टव्यं। सरोमर्षः इत्युक्ते रोमाञ्च सहितः सः, तस्य आहत्य तस्य किम् अभवत्, भगवतः विश्वरूपस्य दर्शने तस्य रोमाञ्चः जातः। कदा अस्माकं रोमाञ्चः भवति इति अस्माभिः स्वयं चिन्तनीयं। यदा तादृशः अनुभवः भवति, आश्चर्यपूर्ण अनुभवः, आनन्ददायकः अनुभवः किल, भावात्मकः अनुभवः, अभावात्मक अनुभवे कदापि रोमाञ्चः न भवति इति सैकालजि मध्ये वदन्ति। यदा मनश्शास्त्ररीत्या चिन्तयामः, अर्जुनस्य अन्तरङ्गे तादृशः विकासः जातः, हृदये तादृशविकासः जातः, सम्पूर्णं प्रपञ्चं, सम्पूर्णं विश्वं सः भगवन्तं पश्यति। कुत्र पश्यति? अस्माकं लौकिकचक्षुषा वयं तादृशं द्रष्टुं शक्नुमः वा? तादृश दर्शनं न भवति। तदर्थमेव पूर्वश्लोकेषु उक्तं तस्य विशेषदृष्टिः दत्तः। विशेषदृष्टिः दत्तः इत्युक्ते कः अर्थः? ज्ञानेन, ज्ञानचक्षुषा समग्रप्रपञ्चे अपि सर्वत्रापि प्रत्येकम् एकैकं वस्तुः अपि सः कथं दृष्टवान्? सर्वत्र भगवान् अस्ति इति अनुभूतवान्। तदेव अनन्तरं सरोमर्षः, तेन तादृशदर्शनेन अस्माकमपि आत्मानुभूतिः यदा भवति, सर्वत्र यदा वयं भगवन्तम् अनुभोक्तुं शक्नुमः, भगवन्तं द्रष्टुं शक्नुमः, तस्मिन् सन्दर्भे अस्माकमपि रोमाञ्चः भवति। सः अर्जुनः विस्मितः, सः कथं, तस्मिन् कीदृशपरिवर्तनम् अभवत्, तत्र सः विस्मितः जातः, अद्भुतस्तब्धः जातः, सः आश्चर्यचकितः, सः शिरसा, तेन किं कर्तुं शक्यते? तादृश अनुभवसन्दर्भे सः शिरसा भगवन्तं प्रणम्य, तत्र विनयः आगतः। वदति किल, विद्या ददाति विनयः। समग्रज्ञानेन अहङ्कारः न भवति। यथार्थज्ञानेन, यथार्थ अवगमनेन, साक्षात् अनुभवेन किं भवति? विनयः जातः। तेन सः भगवन्तं प्रणम्य एषः एव देवः इति सः अवगतवान्। एषः एव सर्वत्र स्थित्वा सर्ववस्तुषु सः स्थित्वा तस्य प्रकाशरूपेण तम् अभिव्यञ्जयति। तद् भगवान् एव सर्वस्यापि प्रकाशस्य कारणीभूतः एषः एव इति सः अवगच्छति। देवं प्रणम्य कृताञ्जलिः अभाषत। तत्र अञ्जलिसहितः सः एवं वक्तुम् आरब्धवान्। अस्मिन् श्लोके किम् अस्ति? एतावत् पर्यन्तं सः भगवन्तं कृष्णं कथं दृष्टवान् आसीत्? माधवः, केशवः, मम मित्रं, मम बन्धुः इत्यादि रूपेण सः पश्यन् आसीत्। एतत् सर्वं सत्यमेव, तद्दर्शनं सर्वं सत्यमेव, किन्तु एषः एव साक्षात् देवः इति यदा सः अवगतवान्, इत्युक्ते कथं सः एषः एव देवः इति अवगतवान्? सर्वत्र सः एव अस्ति,
वस्तुषु सः स्थित्वा सः सर्वान् प्रकाशयति. तस्य प्रकाशः, तस्य ज्ञानं तदस्ति इति कथं वयम् अवगच्छामः? भगवान् तत्र अस्ति इति कारणेन एव, भगवतः सान्निध्येन एव तदस्ति इति वयम् अवगन्तुं शक्नुमः. तादृशरीत्या कृताञ्जलिः अभवत्. तस्मिन् समये प्रणम्य अञ्जलिसहितः सः एवम् उक्तवान्. किम् उक्तवान् इति अग्रे पश्यामः. अग्रिमश्लोकद्वयम् अथवा बृहत् श्लोकः अस्ति, पश्यामः. तस्य सामान्य अर्थावगमनम् अभवत् इति चिन्तयामि. अग्रिमः श्लोकः. अर्जुन उवाच. एतत् सर्वं दृष्ट्वा तस्य प्रतिकरणम् अस्मिन् श्लोके अस्ति. पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान्. किं किं दृष्टवान् इति सः सर्वस्यापि कथनम् अत्र करोति. पश्यामः. श्लोकमेकवारमपि पठामः. अर्जुन उवाच. पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान्. सर्वे मिलित्वा पठामः. अर्जुन उवाच. पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान्. पदच्छेदः. पश्यामि देवांस्तव, देव अनन्तरं तव देव, देवांस्तव तव देव. पश्यामि देवान् तव देव देहे सर्वांस्तथा, सर्वान् तथा, सर्वांस्तथा भूतविशेषसङ्घान्, भूतविशेषसङ्घान् इत्येव. ब्रह्माणम् ईशं, ब्रह्माणमीशं, ब्रह्माणम् ईशं कमलासनस्थम् अनन्तरं ऋषींश्च, ऋषीन् च, ऋषींश्च सर्वानुरागांश्च, सर्वानुरगांश्च, सर्वान् उरगांश्च दिव्यान्, दिव्यान् देव. पदानि कानि? पश्यामि देवान् तव देव देहे सर्वान् तथा भूतविशेषसङ्घान् ब्रह्माणम् ईशं कमलासनस्थं ऋषीन् च सर्वान् उरगान् च दिव्यान्. एतानि पदानि. पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान्. पश्यामि इत्युक्ते किम्? अहं पश्यामि, अहम् अवलोकयामि. केवलम् अस्माकं
लौकिकनेत्रद्वारा दर्शनं केवलं न, सम्पूर्ण अवलोकनम् इत्यर्थः। अहम् अवलोकयामि। किम् अवलोकयामि? देवान्, इत्युक्ते ये सुराः देवाः सन्ति ते देवान् तव देव हे ईश्वर देहे भवतः शरीरे सर्वान् सकलान् तथा भूत विशेष संघान विशेष प्राणिमात्रान ब्रह्माणं चतुर्मुखम ईशम ईश्वरम महेश्वरम कमलासनस्थम कमलासने स्थितं ब्रह्माणं अनन्तरं शिवम अनन्तरं विशेष प्राणीन् सर्वानपि तत्र पश्यति। ऋषीन्, ऋषि इत्युक्ते ऋषि मुनयः, ते मुनीन्, सर्वान् सकलान् उरगान् च सर्पान् च दिव्यान् दिवि स्थितान्। इतोपि अग्रे अस्ति इति कारणेनैव तत्र तादृशं समापयति। अत्र किं किं वदति इति पश्यामः। किं किं तत्र भगवतः शरीरे अथवा अस्मिन् प्रपञ्चे किं किम् अस्ति इति सः अवलोकयति। कथम् अवलोकयति? देवाः, प्रथमं सर्वेपि देवाः, अनन्तरम् ईश्वरः इत्युक्ते ईश्वरस्य भगवतः शरीरे इत्युक्ते भौतिक शरीरे न, समग्र प्रपञ्चे अद्य पर्यन्तम् एतावत् पर्यन्तं सर्वं व्यष्टिरूपेण दृष्टवान् अर्जुनः इदानीं दिव्यचक्षुषा तस्य अनुभवः जातः। कथम् अनुभवः जातः? सर्वत्र भगवान् अस्ति, सर्वम् अपि भगवान् एव इति सः दर्शनं प्राप्नोति। अन्यथा यदा वयं चित्राणि पश्यामः, भगवतः एक बृहत् शरीरं कृत्वा तत्र एकैक रूपं न द्रष्टव्यं, तत्र तादृशं पश्यामः चेत् न चलति किल। तस्मात् किं करणीयमस्ति? सर्वत्रापि भगवन्तं पश्यन्ति, सर्वत्रापि भगवन्तं पश्यामः इत्युक्ते प्रत्येकं रूपमपि भगवतः रूपमेव इति दर्शनं प्राप्तव्यम्। तदेव अवलोकनेन तादृश अवगमनं भवति। कुत्र एतद् दर्शनं सञ्जातम्? अन्तरङ्गे। यदा सः बाह्य चक्षुषः निमीलनं कृत्वा ध्याननिरतः यदा जातः, संपूर्ण ध्याने यदा सः लयं प्राप्तवान्, तस्मिन् सन्दर्भे सः रोमाञ्चकञ्चुकितः जातः, तस्य अनुभवः जातः। सः अवगच्छति, सर्वमपि तस्य अनुभवतले भवति। समग्र प्रपञ्चे अपि सर्वत्रापि भगवान् एव अस्ति इति सः अवगच्छति। कथम् अवगच्छति? तत्र कथं पदानि सः दत्तवान् अस्ति? देव इत्येव सर्वत्र दत्तवान् अस्ति किल। देवशरीरे इति। देवः इत्युक्ते कः अर्थः तत्र? देवः इत्युक्ते दिव् इत्युक्ते प्रकाशः। ज्ञानेन एव तादृश अवगमनं भवति इत्यर्थः। ज्ञानमेव, ज्ञानचक्षुषा एव तादृशदर्शनं वयं प्राप्तुं शक्नुमः। एतत् पूर्वमपि भगवान् एव सर्वत्र अस्ति, किन्तु अस्माकम् अनुभवः कदा भवति इत्येव प्रश्नः। अस्माकम् अनुभूतिः कदा भवति? अस्माकम् अनुभवः कदा भवति? अस्माकम् अनुभवेन वयं सम्पूर्णतया सर्वत्र भगवान् एव अस्ति इति समष्टि दर्शनं यदा प्राप्नोति, तादृश अनुभूतिः एव किम् इति वदति? विश्वरूप दर्शनम् इति वदति।
विश्वरूपदर्शनम् इत्युक्ते अन्तः आन्तरङ्गिकदर्शनम् अस्माकं नेत्रनिमीलनेन नेत्रयोः निमीलनानन्तरं सर्वत्र यदा प्रकाशः भवति देवत्वं सर्वत्र यदा भवति दिवि इति तदा एव समग्रमपि भगवतः शरीरमेव इति अस्माकम् अवगमनं भवति तादृशं सर्वमपि भगवान् इति सूचयितुमेव तत्र भिन्न गणे विद्यमान वस्तून् सूचितवन्तः किं वदति प्रथमं सृष्टिकर्ता सृष्टेः आरम्भे ब्रह्माणं चतुर्मुखः ब्रह्मा अनन्तरं स्थिति देवः नारायणः विष्णुः लयस्य देवः शिवः सृष्टि स्थिति संहार मूर्तयः त्रिमूर्तयः अपि एकत्र एव सः पश्यति अनन्तरं ऋषीन् तत्र एकः क्रमः अस्ति कथं पश्यति प्रथमं देवाः प्रथमं सृष्टिक्रमाः तदनन्तरं देवान् पश्यति देवान् सः अनुभवति अनन्तरं ऋषयः इत्युक्ते तेषामेव स्वरूपं मुनयः एतत् सर्वम् उक्त्वा सर्वान् इति उक्त्वा अन्ते कुत्र आनयति उरगान् सर्पान् अपि किमर्थं सर्पान् इत्यपि वदति सामान्यजीविनः अपि ततः आरभ्य दिव्यं यद् अस्ति अद्भुतकरं यदस्ति अथवा सृष्टेः कारणीभूतः कः अस्ति ब्रह्म पर्यन्तं सर्वमपि ईश्वरमयम् एव सर्वमपि भगवान् एव इति सः अनुभवति कदा अनुभवति यदा समग्र दर्शनं सः प्राप्तवान् अद्यः पर्यन्तं पृथक् पृथक् इति सः पश्यन् आसीत् भगवतः अनुग्रहेण समग्रमपि एकमेव अद्वैत दर्शनं सः प्राप्नोति तस्य अन्तरङ्गे सम्पूर्ण अवगमनं ज्ञानेन प्रकाशेन सः तादृश अनुभवं प्राप्नोति समग्र प्रपञ्चमपि भगवतः शरीरमेव इति सः अवगच्छति तस्य अवलोकनेन सः अवगतवान् इत्यर्थः अस्माभिः अपि अवगन्तुं शक्यते कथम् अवगन्तुं शक्नुमः वयम् अपि तादृशज्ञानं यदा प्राप्नुमः तादृशज्ञानप्राप्तिः एव भगवद्गीता पठनस्य लक्ष्यं भगवद्गीता पठनेन अस्माकं स्वधर्मानुष्ठानेन कर्मकरणेन निष्कामकर्मकरणेन कथम् अस्माकं मनःशुद्धिः भवति मनःशुद्धिः यदा भवति तदानीम् अन्तः प्रकाशः सञ्जातः भवति अथवा पूर्वमेव अन्तः अस्ति सः प्रकाशः किन्तु वयं किमर्थं न पश्यामः तत् सम्पूर्णमपि आच्छादितमासीत् तस्य प्रकाशः अस्ति चेदपि प्रकाशः बहिः न आगच्छति कारणम् अज्ञानेन आवृतमासीत् तस्य अज्ञानस्य दूरीकरणेन कथम् अज्ञानस्य दूरीकरणं कुर्मः अज्ञानस्य दूरीकरणाय अस्माभिः ज्ञानप्राप्तिः आवश्यकी ज्ञानं कथं प्राप्तुं शक्नुमः तत्र ज्ञानं सम्भवति कथं ज्ञानं सम्भवति यदा
मालिन्यस्य अथवा निष्कासनं ततः भवति अथवा मनःशुद्धिः यदा भवति। मनःशुद्धिः कथं भवति? तदर्थं कर्म करणसन्दर्भे फलप्राप्तिम् अविचिन्त्य निष्काम कर्म करणेन हृदयशुद्धिः भवति। यदा हृदयशुद्धिः भवति तस्मिन् हृदये तत्र ज्ञानस्य प्रकाशः स्वयमेव तत्र सम्भवति। तस्मिन् ज्ञाने समग्रं विश्वमपि समानमेव उरगतः ब्रह्म पर्यन्तं चतुर्मुख पर्यन्तं सृष्टेः कारणीभूतः कः अस्ति तावत् पर्यन्तं समग्रमपि एकस्य चैतन्यस्य विशेषः इति अवगमनं भवति। कथं तादृश अवगमनं प्राप्नोति? अवलोकनेन। अवलोकनेन वयं तद् द्रष्टुम् अवगन्तुं शक्नुमः इति श्लोकेऽस्मिन् वदति। अन्वयः कथं भवति? देव तव देहे सर्वान् देवान् तथा भूतविशेषसङ्खान् कमलासनस्थं ब्रह्माणम् ईशं सर्वान् ऋषीन् च दिव्यान् उरगान् च पश्यामि। कथमस्ति इति पश्यतु। पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्खान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान्। एवं समग्र दर्शनं कथं भवति, किं किं दृष्टवान् इति वदति। तस्य तात्पर्यं देव तव देहे अर्जुनः वदति देव कथम् आह्वयति इति पश्यतु। देव इति आह्वयति, प्रकाशस्वरूप इति आह्वयति। तव देहे इत्युक्ते प्रकाशे इत्यर्थः। तव देहे सकलान् देवान् तथा स्थावर जंगमात्मक भूत विशेष समुदायान्। स्थावरं जंगमम् इत्युक्ते यद् चलति यद् न चलति, यद् एकत्र तिष्ठति यद् सर्वत्र चलति, तत् सर्वमपि स्थावरवस्तूनि जंगमवस्तूनि अपि स्थावर जंगमात्मक भूत विशेष समुदायान् पद्मासने स्थितं ब्रह्माणं पार्वतीपतिम् ईश्वरं सकलान् ऋषीन् मुनीन् दिवि स्थितान् सर्पान् च पश्यामि। किमर्थं सर्पान् इति तत्र उक्तम्? अन्तिमपर्यन्तम् उरगपर्यन्तम् अपि यदस्ति सृष्टेः भिन्न भिन्न रूपाणि सर्वमपि एकमेव इति दर्शनं सः प्राप्तवान् इत्यर्थः। अग्रिम श्लोकं प्रति गच्छामि चिन्तयामि। 16 श्लोकः। अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तथा नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप। विश्वरूप दर्शनं कथं भवति इति। अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप पश्यामि विश्वेश्वर विश्वरूप। सर्वे मिलित्वा पठामः।
अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप. इदानीं पठितुं शक्नुमः. इदानीं पदच्छेदं पश्यामः. अनेकबाहूदरवक्त्रनेत्रम्, एवमेव अनेकबाहूदरवक्त्रनेत्रम्, पश्यामि त्वां सर्वतोऽनन्तरूपं, सर्वतः अनन्तरूपं, सर्वतोऽनन्तरूपं, नान्तं न अन्तं, न मध्यं न मध्यम् इत्येव, न पुनस्तवादिं, पुनः तव आदिं, पुनस्तवादिं, न पुनस्तवादिं, न पुनः तव आदिं, पश्यामि विश्वेश्वर विश्वरूप, पश्यामि विश्वेश्वर विश्वरूप. कानि पदानि सन्ति? अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतः अनन्तरूपं, न अन्तं न मध्यं न पुनः तव आदिं पश्यामि विश्वेश्वर विश्वरूप. अर्थ चिन्तनं कुर्मः. अनेकबाहूदरवक्त्रनेत्रम्, अनेक बाहु हस्तः, अनेक हस्त उदर मुख नयनम् इत्यादि, अनेक बाहु उदर वक्त्र नेत्रम्. वक्त्रम् इत्युक्ते मुखम्, अनन्तरं नेत्रं, नेत्रं नयनम्. अनेक हस्तोदर मुख नयनम् इत्यर्थः. पश्यामि वीक्षे, अहं पश्यामि. त्वां कं भगवन्तं भवन्तं, सर्वतः सर्वत्र, अनन्तरूपं विशालरूपं. कथम् अहं भवतः विशालं रूपं पश्यामि इत्युक्ते अहं सर्वत्र भवन्तम् अनुभवामि, भवन्तं पश्यामि. न अन्तं, तस्य अन्तं नास्ति, न लयं नास्ति, न मध्यं, तस्य मध्यं नास्ति, न स्थितं, लयं नास्ति, स्थिति नास्ति, आविर्भावः नास्ति. न पुनस्तव, न पुनः तव आदिं, भवतः आदिः नास्ति, अन्तः अपि नास्ति, मध्ये विद्यमान स्थितिः अपि नास्ति, सृष्टि अपि नास्ति, स्थितिः अपि नास्ति, संहारः अपि नास्ति. तादृशं भगवतः रूपं सदा सर्वदा तिष्ठति इति रूपम्. आदिम् अपि नास्ति, स्थितिम् अपि नास्ति, मध्यम् अपि नास्ति, अन्तम् अपि नास्ति. तादृशं रूपं वीक्षे, पश्यामि. विश्वेश्वर, जगदीश्वर, विश्वरूप, सर्वरूप इति वदति. यदा वर्णनं कृत्वा कृत्वा तस्य अन्तरङ्गे संतृप्तिः न भवति, तादृश अनुभवं सः अर्जुनः प्राप्तवान् इति कारणेन. पश्यतु, अस्माभिः अवगन्तव्यं कार्यं किमस्ति. प्रत्येकं श्लोकं यदा वयं पठामः, अत्र विश्वरूपदर्शनसन्दर्भे एकैकत्रापि भवति, अस्मान् बोधयति समग्रप्रपञ्चमपि भगवान् इति पश्यति. तत्र कालः अपि नास्ति, स्पेस् अपि नास्ति, टैम् अपि नास्ति. ततोपि अग्रिमं दर्शनं, ततोपि अग्रे, यदा कालातीतः यदा भवति, तदेव अत्र वदति किल, अन्तं नास्ति, मध्यं नास्ति, अनन्तरम् उत्पत्तिः नास्ति. एतत्त्रयमपि नास्ति इत्युक्ते कः अर्थः? कालातीतः अस्ति. तादृशदर्शनं यदा प्राप्नोति तदा एव विश्वरूपदर्शनं भविष्यति. तत् पश्यति अनन्तरं गच्छति इति अस्ति वा? न, सदा सर्वदा एवमेव तिष्ठति. अनन्तरं आरम्भः मध्यं समापनम् इति भवति वा? न, सदा सर्वदा समानरीत्या दर्शनं प्राप्तव्यं. तत् कुत्र प्राप्तव्यं?
സർവത്ര അനേകബാഹൂദരവക്ത്രനേത്രം പശ്യാമി ത്വാം സർവതോനന്തരൂപം നാന്തം ന മധ്യം ന പുനസ്തവാദിം. അന്തം നാസ്തി, മധ്യം നാസ്തി, ആദി നാസ്തി. പശ്യാമി വിശ്വേശ്വര വിശ്വരൂപ. പുനഃ പുനഃ വിശ്വം സമ്പൂർണം തദേവ അസ്തി. ഹേ വിശ്വേശ്വര, ഭഗവാൻ ഏവ സർവത്ര അസ്തി. ഭഗവതഃ രൂപമേവ, ഭഗവതഃ ശരീരമേവ ഏതത് സർവം. സർവത്ര ഭഗവാൻ അസ്തി ഇതി അനുഭവം യത് സഹ പ്രാപ്തവാൻ തസ്മിൻ അനുഭവേ കീദൃശ ആനന്ദഃ ഭവതി ഇതി കാരണേന തത് പുനഃ പുനഃ സഹ തസ്യ ഉല്ലേഖനം കരോതി. പശ്യാമः തസ്യ അന്വയം. വിശ്വേശ്വര വിശ്വരൂപ കഥമൻ ആഹ്വയതി ഇതി പശ്യതു. വിശ്വേശ്വര വിശ്വരൂപ ത്വാം അനേകബാഹൂദരവക്ത്രനേത്രം. ഏകൈകം അസ്മാഭിः ചിന്തയിതുമപി ശക്യത്തെ തസ്യ. ബാഹു ഉദരം വക്ത്രം നേത്രം ഏതത് സർവം കിമർത്ഥം വദതി? ബാഹു കർമ്മ കരോതി തസ്യ ബോധനാർത്ഥം കില. ഹസ്തേനേവ വയം കാര്യം കുർമഃ. അപ്പൊ അനേകവിധ കർമാണി. തദേവ അനേകബാഹു ഉദര സർവമപി സ്വീകരോതി ഉദരദ്വാര. സമ്പൂർണ്ണ സ്വീകരണമപി ഏകത്രേവ, സമ്പൂർണ്ണ ദാനമപി ഏകത്രേവ, സമ്പൂർണ്ണ കരണമപി ഏകസ്മിൻ ഏവ സന്ദർഭേ ഏകസ്മിന്നേവ വിഷയേ ഏകത്രേവ തത് കർത്തും ശക്യത്തെ. കർമ്മ രീതിയാ പശ്യതു അഥവാ യജ്ഞരീത്യാ പശ്യതു. ബാഹൂദര വക്ത്ര മുഖ ഏകൈകസ്യ മുഖമപി പൃഥക് പൃഥക് ഇതി അസ്മാകം മനസി ഭാതി. കിന്തു സർവമപി ഏകമേവ. നേത്ര കേന ഏതത് സർവം വയം പശ്യാമः? നേത്രാണാം ദ്വാരാ വയം പശ്യാമः. പൃഥക്ത്വം കുത്ര അസ്തി ഇതി വയം ചിന്തയാമः. കേന വയം പശ്യാമः? ഏതദ്വയമപി സൂചിതം. ഏവം കർമ്മ കേന വയം കുർമഃ, തസ്യ ഫലം കഥം വയം ഉപയോഗം കുർമഃ. ഏതത് സർവം സമാനമേവ ഇതി സൂചയിതുമേവ തത്ര വിദ്യമാനാനി പദാനി താദൃശ സൂക്ഷ്മതയാ തസ്യ പ്രയോഗः अस्ति. അനേകബാഹൂദരവക്ത്രനേത്രം ഏതത് സർവം കിം? പശ്യാമി ത്വാം സർവതോനന്തരൂപം. ഏതത് സർവമപി സമാനമേവ ഇതി അഹം അവഗച്ഛാമി. നാന്തം ന മധ്യം ന പുനസ്തവാദിം. ആദി നാസ്തി, മധ്യം നാസ്തി, അന്തം നാസ്തി. ഇത്യുക്തെ സമയാതീതഃ അസ്തി, കാലാതീതഃ അസ്തി, അനന്തഃ അസ്തി. സദാ സർവദാ അസ്തി ഇത്യർത്ഥഃ. സർവത്ര സഹ അനുഭവഃ ഭവിഷ്യതി ഇത്യർത്ഥഃ. പശ്യാമി വിശ്വേശ്വര വിശ്വരൂപ. ഹേ വിശ്വേശ്വര, ഹേ വിശ്വരൂപ, അഹം തത് അനുഭവാമി ഇദാനിം ഇതി അർജുനഃ വദതി. സാമാന്യാർത്ഥഃ ജഗദീശ്വര സർവരൂപ ത്വാം തവ ബഹു ഹസ്തം ബഹു മുഖം ബഹു നയനം അനന്തം ച സ്വരൂപം പശ്യാമി. തവ മൂലം മധ്യം ച അന്തം ജ്ഞാതും ന ശക്നോമി. ഏതാവത് ദൃഷ്ടവാൻ ചേതപി സഹ കിം വദതി? അഹം സമ്പൂർണതയാ അവഗന്തും ന ശക്നോമി. ഏകമപി ശ്ലോകം ദ്രഷ്ടും ശക്നുമഃ. കിരീടിനം ഗദിനം ചക്രിണം ച തേജോരാശിം സർവതോ ദീപ്തിമന്തം പശ്യാമി ത്വാം ദുർനിരീക്ഷ്യം സമന്താത് ദീപ്താനലാർക്കദ്യുതിമപ്രമേയം. പശ്യാമः പുനഃ അപി. കിരീടിനം ഗദിനം ചക്രിണം ച തേജോരാശിം സർവതോ ദീപ്തിമന്തം
पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्काद्युतिमप्रमेयम्। पश्यतु पदच्छेदं पश्यामः। किरीटिनं गदिनं चक्रिणं च सर्वं पदच्छेदं कृत्वा एव तत्र लिखितमस्ति। किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो इत्युक्ते सर्वतः दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिम् अप्रमेयम्। दीप्तानलार्कद्युतिम् अप्रमेयम्। अनन्तरं किरीटिनं, किरीटं यः धृतवान् सः मुकुटधारिणं, गतिनं गदाधारिणं, गदिनं इत्युक्ते गदा यः धृतवान् सः गदाधारी। किरीटिनं गदिनं चक्रिणं च चक्रधारिणं च तेजोराशिं कान्तिमन्तं, तेजः इत्युक्ते कान्ति शोभा, सर्वतः समन्तात् दीप्तिमन्दं तेजस्विनं पश्यामि अहम् अवलोकयामि त्वां भगवन्तं दुर्निरीक्ष्यं द्रष्टुं कठिनं समन्तात् सर्वतः दीप्तानलार्कद्युतिं प्रदीप्ताग्नितुल्य तेजसम् अप्रमेयं विज्ञातुम् अशक्यम्। प्रत्येकं पदानाम् अर्थान् वयं दृष्टवन्तः। किरीटिनम् इत्युक्ते यः किरीटं धृतवान् सः तम् इत्यर्थः। मुकुटधारिणं किरीटं धृतवान् तं, गदिनं गदां धृतवान् तं, चक्रिणं भगवतः रूपस्य वर्णनं करोति। चक्रिणं चक्रं यः धृतवान् सः, तेजोराशिं सः कीदृशः अस्ति, कान्तियुक्तः अस्ति, समन्ताद् दीप्तिमन्तं सर्वतः तेजस्विनं, सर्वदा तेजः तत्र अस्ति इति कारणेन तेजस्वी। पश्यामि तादृशं भगवन्तम् अहं पश्यामि। त्वां भगवन्तं दुर्निरीक्ष्यं द्रष्टुं बहु कष्टकरमस्ति, द्रष्टुं कठिनमस्ति, तावत् सरलतया द्रष्टुं न शक्नोति। समन्तात् सर्वतः दीप्तानलार्काद्युतिं, कारणं किं, तादृशप्रकाशस्वरूपी अस्ति। प्रदीप्ताग्नितुल्य तेजसम्, अग्नि यदा ज्वलति तत्र कथं वयं द्रष्टुं शक्नुमः, अग्नेः तत् प्रकाशकारणेन तत् वयं द्रष्टुं न शक्नुमः। अथवा अनेक सूर्याः अनेक आदित्याः पूर्वमुक्तं खलु मिलित्वा प्रकाशं करोति चेत् कथं द्रष्टुं शक्नुमः, तादृशप्रकाशः अप्रमेयं, तेन कारणेन ज्ञातुमेव अशक्यं तादृशं रूपम् इत्यर्थः। कथं वदति तस्य अन्वयः, त्वां किरीटिनं गदिनं चक्रिणं तेजोराशिं सर्वतो दीप्तमन्तं समन्ताद् दीप्तानलार्कद्युतिम् अप्रमेयं दुर्निरीक्ष्यं च पश्यामि इत्यर्थः। सामान्य अर्थः, त्वं किरीटवान् गदाधरः चक्रपाणिः तेजस्वी दीप्तिमान् द्रष्टुम् अशक्यः, कान्त्याः अग्नेः सूर्यस्य च समानः अप्रमेयश्च वर्तसे, तादृशं त्वाम् अहं पश्यामि। द्रष्टुं कठिनमस्ति, कष्टकरमस्ति,
किन्तु द्रष्टुं शक्यते इति कथं सूचयति? पश्यामि इति वदति। अहं पश्यामि, कं पश्यामि? तादृशस्वरूपं। कथं वर्णनं करोति इति पश्यतु। प्रथमं तस्य स्वरूपस्य वर्णनं करोति। किरीटं धृतवान्, गदाधरः अस्ति, चक्रपाणिः अस्ति। सर्वमपि एकैकस्य कार्यस्य सूचनां करोति। किरीटम् अस्ति इत्युक्ते का? सः एव राजा, क्षत्रियकुले उत्पन्नः, सर्वत्र शासनं कर्तुं योग्यः, तादृश सम्पूर्ण तेजः। गदाधरः, गदां धृतवान् अस्ति। सर्वान् धार्मिकमार्गे नेतुं ये भिन्नरूपेण गच्छन्ति तान् सर्वान् अपि धार्मिकमार्गे नेतुमेव सः गदां धृतवान्। अन्ततो गत्वा किमपि न शृणोति चेत् तत् समापयितुं तस्य हस्ते अस्ति किं? चक्रं। चक्रं तु सर्वदा कार्यं करोति सुदर्शनम्। एतत् सर्वं धृत्वा, इत्युक्ते एतस्य प्रपञ्चस्य सम्पूर्णचालनं सः करोति इत्यर्थः। सृष्टिः भवतु, स्थितिः भवतु, अतः एतस्य लयः भवतु। त्रयमपि सूचितवन्तः। कथम् एतस्य पालनम्, एतस्य उद्भवः, एतस्य लयः। क्षम्यताम्। एतत्त्रयमपि भगवतः एव शक्तिः अस्ति। सा शक्ति कीदृशी शक्तिः अस्ति? तेजस्वी अस्ति। पश्यतु, दीप्तिमान् अस्ति। तस्य तेजः कीदृशः तेजः अस्ति इति सूचयितुं वदति। अस्माभिः सोढुम् अशक्यमस्ति। केन कारणेन? कान्त्या। तस्य उदाहरणरूपेण वदति। सूर्यस्य अत्यन्त सम्यक् ज्वलति, वयं द्रष्टुं न शक्नुमः। अस्माकं नेत्रयोः सामर्थ्यं तावत् नास्ति इत्यर्थः, ततोपि अतीतमस्ति इत्यर्थः। एतयोः नेत्रयोः सामर्थ्यस्य बहिः अस्ति तत् कार्यम् इति वदति। इत्युक्ते लौकिकनेत्रद्वारा द्रष्टुं न शक्नुमः, किन्तु कथं द्रष्टुं शक्नुमः? आन्तरिकदर्शनम् अवलोकनेन वयं प्राप्तुं शक्नुमः। सूर्यस्य च समानः तादृशप्रकाशस्वरूपी। सः तु प्रकाशस्वरूपी अस्ति, वयं न पश्यामः इति कारणं किं? तस्य अस्माकम् अवलोकनं सम्यक् नास्ति इति कारणेनैव। अप्रमेयश्च वर्तसे, अर्जुनः अनुभूय वदति। सः तादृशं त्वाम् अहं पश्यामि। एतत् सर्वैः अपि द्रष्टुं शक्यते, कारणम् अहं पश्यामि, किन्तु तदर्थं किं करणीयम्? अवलोकनं, चिन्तनं, ध्यानं। एतयोः नेत्रयोः निमीलनम्, एतत् सर्वं कृत्वा समग्रचिन्तनेन समग्रविश्वरूपस्य अनुभवं वयं प्राप्तुं शक्नुमः। तत् अनुभवं कियत् आनन्दकरमस्ति इति प्रत्येकं श्लोके प्रत्येकं कार्याणि स्वीकृत्य तत्र पश्यतु। किरीटिनं, गदाधरं, चक्रपाणिं भगवतः वर्णनं करोति एकस्मिन् पार्श्वे, तेन एव अन्यकार्याणि सूचयति। इत्युक्ते शासनं कर्तुं योग्यः, धर्ममार्गेण सर्वान् पालयितुं योग्यः, तदर्थमेव गदाधरः। एतत् सर्वमपि न करोति चेत् तं लयं प्रापयितुमपि चक्रम्, एतत् सृष्टिस्थितिसंहारं सर्वमपि एकत्र एव दर्शयति तस्य आयुधरूपेण। एतादृश तेजस्वी दीप्तिमान् भगवतः स्वरूपमेव अस्ति। किम्? अस्माकं विश्वरूपदर्शनम् इति वदति। एतादृश श्लोकस्य पठनसन्दर्भे अस्माभिः किं चिन्तनीयम्?
विश्वरूपम् इत्युक्ते केवलम् एकचित्रे वयं यदा पश्यामः तादृशं बृहत् शरीरं भगवतः कृत्वा तत्र भिन्नभिन्नरूपाणि चित्रणं कृत्वा न, समग्रप्रपञ्चे सर्वत्रापि सर्वस्मिन् कार्ये अपि भगवन्तम् अनुभोक्तुम् अस्माभिः प्रयत्नः करणीयः। तदानीं वयं भगवन्तं तत्र सर्वत्र यदा अनुभवामः अस्माकं जीवने अपि ईश्वरानुभवः इति आध्यात्मिकजीवनम् इति एका प्रक्रिया चलति। तदेव एतेन स्वीकरणीयं, न केवलम् एकचित्रदर्शनं प्रति न गन्तव्यम् अस्माभिः, तत्र विवरणेन तस्य सम्पूर्णतां समष्टिरूपमपि वयम् अवलोकयितुं प्रयत्नं कुर्मः। तदर्थमेव पृथक् पृथक् भिन्नं भिन्नं एकैकमपि स्वरूपं स्वीकृत्य सर्वमपि पश्यतु, सूर्यः अथवा अग्निः, सर्वं देवः, सर्वं प्रकाशस्वरूपवस्तूनि एव तत्र अस्मान् बोधयति। अस्माकम् अन्तरङ्गे अपि तस्य पठनेन तस्य चिन्तनेन प्रकाशः भवतु इत्येव अर्थः। यदा प्रकाशः भवति, यदा ज्ञानं भवति, यदा तादृश भावात्मकदर्शनं भवति, तदा वयमपि भगवन्तम् अनुभोक्तुं शक्नुमः, अस्माकमपि आनन्दः भवति इत्यर्थः। सामान्यतया तत्र वयं समापयामः। अद्य श्लोकचतुष्टयं वयं दृष्टवन्तः। पुनः पुनः भवन्तः पठन्तु, प्रत्येकं पदे अपि कथं नूतनरीत्या अर्थान् सन्निवेशयति इति एकवारम् अवलोकनं कुर्मः। तदा अस्माकं गीतापठनमपि अग्रे उत्तमं सञ्जायते। भवतु, एकवारं श्लोकम् उक्त्वा अद्यतनवर्गम् अत्र समापयामः। किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम्। शान्तिमन्त्रमुक्त्वा समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवादः। धन्यवाद। नमस्ते। नमस्ते। धन्यवादः। धन्यवादः बेटा। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः। धन्यवादः महोदय।